बंधव बाल रूप सोई रामु, सब सिद्ध सुलभ जपत जेहि नामु। जय जय श्री सीताराम, जय बजरंगबली महाराज। प्यारे भक्तों, आप सभी को मेरा सादर नमस्कार। प्यारे भक्तों, इस वीडियो के माध्यम से आज हम सभी जानेंगे प्रभु श्री हनुमान जी महाराज का एक सबसे शक्तिशाली व सिद्ध मंत्र, जिस महामंत्र को किसी भी समय कोई भी कार्य करते समय या बिस्तर पर लेटे लेटे या बैठे बैठे ही मन गुनगुनाइए, फिर तुरंत देखिए चमत्कार। प्रभु श्री हनुमान जी महाराज की शीघ्र ही अद्भुत कृपा प्राप्त होगी, जिससे जीवन के कठिन से कठिन कार्य व बहुत दिनों से रुका हुआ कार्य बहुत ही आसानी से व तरक्की के साथ सिद्ध हो जाएगा। प्यारे भक्तों, कोई भी इच्छा व मनोकामना को प्रभु श्री हनुमान जी महाराज का यह सिद्ध मंत्र सच्चे मन से 108 बार नित्य सुनने मात्र से ही बड़ी से बड़ी इच्छा शीघ्र ही पूरी हो जाएगी। प्रिय भक्तों, अगर आपका कोई कार्य बनते बनते बिगड़ जाता है व बहुत दिनों से परेशान हो रहे हो, कई बार कोशिश करने के बाद भी आपको सभी कार्यों में बहुत ही परेशानियों का सामना करना पड़ता है और आपका कार्य सिद्ध नहीं हो रहा है, तो घबराइए मत। जीवन के समस्त संकट को पल भर में हरने वाले प्रभु श्री हनुमान जी महाराज को ध्यान करके व उन पर पूरा भरोसा करके किसी भी एक मंत्र अथवा चौपाई का नित्य जप करें व सच्चे मन से पूरा सुनने का प्रयास करें। फिर देखें प्रभु श्री हनुमान जी महाराज की कृपा से आपका कठिन से कठिन कार्य तुरंत ही सिद्ध हो जाएगा और जीवन के समस्त प्रकार के कार्यों में आने वाली रुकावट हमेशा के लिए समाप्त हो जाएगी और जीवन में सुख समृद्धि व संपन्नता बढ़ने लगेगी। प्यारे भक्तों, अगर आप हनुमान जी महाराज पर पूरा भरोसा करते हैं तो आइए बिना देर के इस महाशक्तिशाली मंत्र को पूरा सुनने का प्रयास करें। इससे पहले हनुमान जी महाराज के सभी भक्तों से मेरा एक छोटा सा निवेदन है कि यदि आप हमारे चैनल पर नए होइएगा तो चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बालाजी महाराज लिखकर अपनी हाजिरी अवश्य लगा दीजिएगा। प्यारे भक्तों, यह महामंत्र कुछ इस प्रकार है। ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोस्तुते। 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 ओम ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते। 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 ॐ श्री वज्रदेहाय। राम भक्ताय वायुपुत्राय नमोऽस्तु ते। ॐ श्री वज्रदेहाय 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 राम भक्ताय वायुपुत्राय नमोऽस्तु।